भगवद्वासुदेवाय अथ तृतीयोऽध्यायः राजोवाच निशम्यदेव स्वभटोपवर्णितं प्रत्याह किन्तां प्रतिधर्मराजः एवं तथाज्ञो व्यतान् मुरारेर्नैदेशिकैर्यस्य वशे जनोऽयम् यमस्य देवशनदण्डभङ्गः कुतश्च नर्षे सुतपूर्व आसीत् एतन्मुने पृच्छति लोकसंशयं न हि त्वदन्यत् इति मे विनिश्चितं श्रीशुक उवाच भगवत्पुरुषै राजनियाम्यः प्रतिहतोद्यमः पतिं विज्ञापयामाशुर्यमं संयमनीपतिं यमदूतावचुः कति सन्ति ह शास्त्रारो जीवलोकस्य वै प्रभो त्रैविध्यं कुर्वतः कर्म फल अभिव्यक्तिहेतवः यदि शुर्भवो लोके शास्त्रारो दण्डधारिणः कस्य स्यातां न वा कस्य मृत्युस्तामृतमेव किन्तु शास्त्री बहुत्वे एषात् बहूनामिव कर्मणां शास्त्री त्वमुपचारो हि यथा मण्डलवर्तिनाम् अतस्त्वमेको भूतानां शेश्वराणाम् अधीश्वरः शास्त्रात् दण्डधरो नृणां शुभाशुभविवेचनः तस्य ते विहितो विहतो दण्डो न लोके वर्तते अधुना चतुर्भिरद्भुतैः सिद्धैराज्ञते विप्रलम्भिता नीयमानं तवा देशादस्माभिर्यातना गृहान् व्यमोचयन पातकी इनम छिद्वा पाशान प्रसह्यते तांस्ते वेदितुमेच्छामु यदि नो मनसे क्षमं नारायणेत्यभिहिते मा भैरित्या ययुर्द्रुतं श्रीशुक उवाच इति देवसा पृष्ठः प्रजा संयमनोयमः पितः स्वदूतान् प्रत्याह स्मरन् पादाम्बुजं हरेः यमोवाच परो मदन्यो जगतस्तस्तु शस्य ओतं प्रोतं पटवद्यत्र विश्वं यदं सतोष स्थिति जन्मनाशा मन्यस्यो तवद यस्य वशे च लोकः यो नाम भीर्वाजि जनान् निजायां बध्नाति तन्त्यामिव दामभिर्गः यस्मै बलिं तैमे नाम कर्म निबन्धबद्धास्थगिता भवन्ति अहं महेन्द्रो निरतिः प्रचेतः सोमोऽग्निरीशः पवनोर्को विरिञ्चः आदित्यविश्वे वसवोऽथ साध्या मरुद्गणा रुद्रगणः शशिदा अन्ये च ये विश्वसृजो मरेशा भृगादयोस्पृष्टरजस्तमस्कः यस्यै तं न विदुस्पृष्टमायः सत्त्वप्रधाना अपि किं तत्त्वने इदं वै नवगोभिर्मनसा शुभिर्वा हृदा गिरा वासुभृतो विचक्षते आत्मानमन्तर हृदि सन्तमात्मनं मनां चक्षुर्यथैव कृतयस्ततः परं तस्य आत्मतन्त्रस्य हरेरधीशितुः परस्य मायाधिपतेर्महात्मनः प्रायेण दूता इह वै मनोहरा सरन्ति तद्रूपगुणस्वभावः भूतानि विष्णुः सुरपूजितानि दुर्दर्शलिङ्गानि महाद्भूतानि रक्षन्ति तद्भक्तिमतः परेभ्यो मत्तस्य मर्द्यानथ सर्वतश्च धर्मं तु साक्षात् भगवत् प्रणीतं न वै विदुर्ऋषयो नादिदेवः न सिद्धमुख्य असुरा मनुष्यः कुतश्च विद्याधरचारणादयः स्वयंभूर्नादः शम्भुकुमार कपिलो मनुः प्रह्लादो जनको भीष्मो बलिर्वय्या शकिर्वयं द्वादशैते बीजानीमो धर्मं भागवतं भटः गुह्यं विशुद्धं दुर्बोधं नियं ज्ञात्वामित्यमश्नुते एतावानेव लोकेऽस्मिन् पुंसां धर्मः परस्मितः भक्तियोगो भगवत् तन्नाम घृणादिभिः नामोच्चारणमाहात्म्यं हरेः पश्यत पुत्रकः अजामिलोऽपि ये नैव मृत्युपाशाद मृत्युपाशादमच्युत एतावतालमघनिर्हरणाय पुंसां सङ्कीर्तनं भगवतो गुणकर्मनाम्नां विकृष्य पुत्रमघवान् यद् यदजामिलोऽपि नारायणेति मीयमाण इयाय मुक्तिं प्रायेण वेद तदिदं न महाजनोऽयं देव्या विमोहित मतिर्वत माययालम् त्रयां जलीकृतमतिर्मधुपुष्पितायां वैतान्यके महति कर्मणि युज्यमानः एवं विमिष्यसुधियो भगवत्यनन्ते सर्वात्मना विदधते खलु भावयोगं ते मेन दण्डमर्हन्त्यथ यद्यमीषां स्यात्पादकं तदभिहन्त्युरुगायवादः ते देवसिद्धपरिगीतपवित्रगाथा एषादव समदृशो भगवत्प्रपन्नः तान्नोपशीदत हरिर्गदया भिभूतान् नैषां वयं नव न च वयः प्रभवामदण्डे तानानयध्वमसतो विमुखान् मुकुन्द पादारवि मकरन्दरसादजस्रं निष्किञ्च न हि परमहंसकुलैरसज्ञैर्जुष्टात् गृहे निरय व्रतमनिबद्धतृष्णान् जिह्वा न वक्ति भगवद्गुणनामधेयं चेतश्च न स्मरति तच्चरणारविन्दं कृष्णायनो नमति यच्छिर एकदापि तानानयध्वमसतो कृतविष्णुकृत्यान् तत्क्षम्यतां स भगवान् पुरुषः पुराणो नारायण स्वपुरुषैर्यदसत्कृतं नः स्वानामहो न विदुषां रचिताञ्जलीनां क्षान्तिर्गरीयसि नमः पुरुषाय भूम्ने तस्मात् सङ्कीर्तनं विष्णुर्जगन्मङ्गलमं महसां महतामपि कौरव्य विध्यैकान्तिकनिष्कृतिं शृणुतां गृणतां शृणुतां गृणतां वीर्याणि युद्यायणि युद्धामानि हरेर्मुहो यथा सुजातया भक्त्या शुद्धे
ناتما برتا ديفي كشانغري قدما مدولين نقنا بشريشتا مايا غنيسو رمتي بينا بهسو انستو كاما هتا اتما رجع قرمستو مي هتا كرم يتا ايه رجع قنا شاد اتمسو بارتي غادي تم بغبان مهتم شانسمتي مشمتا ديو يمكن كراسي نيباتي تاسريا جانم برتيشان كمانا دوشمتا بيبدي تتا هاكراهتي اسمرادن ادياسمي ممكن بغبان كمبو سمبو كتايا ماسمالايا اشينو هاري مرتين ما بعد ما سمعت سستك عندي يوم قسم عدد يوم هاسي هاي انا شركه نقول انها هاي مداري هنا تنعرف انها باشا ديبو جيبي بسامه تنهي تديبو